ॐ श्री परमात्मने नमः। अष्टावक्रगीता अष्टादश प्रकरण श्लोक संख्या 70 पाखरु पाठ करिवा। ध्यान दो। ॐ श्री अष्टावक्र उवाच भ्रमभूतम् इदं सर्वं किंचित् नास्तीति निश्चयी अलक्ष्यस्फुरणा शुद्धः स्वभावेन एव साम्यति। शुद्धस्फुरणरूपस्य दृश्यभावम् अपश्यतः को विधि को च वैराग्यम् को त्यागः को समपि वा स्फुरतः अनन्तरूपेण प्रकृतिं च न पश्यतः को बन्धः को च वा मोक्षः को हर्षः को विषादता बुद्धिपर्यन्तसंसारे मायामात्रं विवर्तते निर्ममः निरहङ्कारः निष्कामः शोभते बुधः अक्षयं गतसन्तापम् आत्मानं पश्यतः मुनेः को विद्या च को वा विश्वं को देहा अहं मम इति वा निरोधादीनि कर्माणि जहाति जडधीजदी मनोरथान् प्रलापाञ्च कर्तुमाप्नोति तत्क्षणात् मन्दः श्रुत्वापि तत्वस्तु न जाहाति विमूढताम् निर्विकल्प बहिर्यत्नात् अन्तः विषयलालसः ज्ञानात् गलितकर्माजः लोकदृष्ट्यापि कर्मकृत् नाप्नोति अवसरं कर्तुं वक्तुमेव न किंचन क्व तमः क्व प्रकाशः वा हानं कोचन किंचन निर्विकारस्य धीरस्य निरातङ्कस्य सर्वदा को धैर्यं क्व विवेकित्वं को निरातङ्कतापि वा अनिर्वाच्य स्वभावस्य निस्वभावस्य योगिनः न स्वर्गः न एव नरकः जीवन्मुक्ति न च एव हि बहुनात्र किं मुक्तेन योगदृष्ट्या न किंचन न एव प्रार्थयते लाभं न लाभेन अनुशोचति धीरस्य शीतलं चित्तम् अमृतेन एव पूरितं न शान्तं स्तौतिं निष्कामः न दुष्टम् अपि निन्दति समदुःखसुखतृप्तः किंचित् कृत्यं न पश्यति धीरः न द्वेष्टि संसारम् आत्मानं न दिदृक्षति हर्षामर्षविनिर्मुक्तः नामृतः न च जीवति निस्नेहः पुत्रदारादौ निष्कामः विषयेषु च निश्चिन्तः स्वशरीरेऽपि निरासः शोभते बुधः
तुष्टिः सर्वत्र धीरस्य यथा पतितवर्तिनः स्वच्छन्दचरतः देशात् यत्र अस्तमितसायिनः पततु उदितु वा देहः नस्य चिन्तामहात्मनः स्वभावभूमिविश्रान्ति विस्मृताशेषसंसृतेः अकिञ्चन कामचारः निर्द्वन्द्वः छिन्नसंशयः असक्तः सर्वभावेषु केवलः रमते बुधः निर्ममः शोभते धीरः समलोष्टस्मकाञ्चनः सुभिन्नहृदयग्रन्थिः विनिर्धूतरजः तमः सर्वत्र अनवधानस्य न किञ्चित् वासना हृदि मुक्तात्मनः वितृप्तस्य तुलना केन जायते जानन् अपि न जानाति पश्यन् अपि न पश्यति ब्रुवन् अपि न च ब्रूते कान्यनिर्वासनात्रिते भिक्षु वा भूपतिः वापि जः निष्कामः सः शोभते भावेषु गलिता यस्य शोभना मतिः क्व स्वाच्छन्द्यं क्व संकोचः को वा त्वप्तविनिश्चयः निर्व्याजार्जवभूतस्य चरितार्थस्य योगिनः आत्मविश्रान्तितृप्तेन निरासेन गतार्तिना अन्तः यत् अनुभूयेत तत्कथं कस्य कथ्यते सुप्तः अपि न सुसुप्तौ च स्वप्ने अपि शायितः न च जागरे अपि न जागर्ति धीरः तृप्तः पदे पदे ज्ञः सचिन्तः अपि निश्चिन्तः स इन्द्रियः अपि निरिन्द्रियः सबुद्धिः अपि निर्बुद्धिः सहंकार अनहंकृतिः न सुखी न च वा दुःखी न विरक्तः न संगवान् न मुमुक्षु न वा मुक्तः किंचित् न च किंचन विक्षेपे अपि न विक्षिप्तः समाधौ न समाधिमान् जाडये अपि न जडः धन्यः पाण्डित्ये अपि न पण्डितः मुक्तः यथास्थितिः स्वस्थः कृतकर्तव्यनिवृत्तः समः सर्वत्र वैतृष्णात् न स्मरति अकृतं कृतं न प्रीयते वन्द्यमानः निन्द्यमानः न कुप्यति न एव उद्विजति मरणे जीवने नाभिनन्दति न धावति जनाकीर्णं नारण्यम् उपशान्तधी यथा तथा यत्र तत्र समः एव अवतिष्ठते यथा तथा यत्र तत्र समः एव अवतिष्ठते। ॐ शान्ति शान्ति शान्तिः।